ശ്രീ വിഷ്ണു സഹസ്രനാമ സ്തോത്രം എല്ലാവർക്കും ചൊല്ലാം ഓം ശാന്താകാരം ഭുജഗശയം പത്മനാഭം സുരേശം വിശ്വാധാരം ഗഗനസദൃശം മേഘവർണം ശുഭാങ്കം ലക്ഷ്മം കമലനയനം യോഗി ഹൃദ്യാനഗമ്യം വന്ദേ വിഷ്ണു വാഭയഹരം സർവലോകൈകാഥം मेघश्यामं पीतकौशेयवासं श्रीवल्साङ्गं कौस्तुभोभासिताङ्गं पुण्योपेदं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनादम् सशङ्खचक्रं सकिरीडकुण्डलं सपीदवस्त्रं सरसीरुहेक्षणं सहारवक्षस्तरशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं पारिजादस्य हेम सिंहासनोपरि आसीनमम्बुदश्यामं मायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं रुक्मिणी रुक्मिणीसत्यभामाभ्यां सहिदं कृष्णमाश्रये ॐ विश्वं विष्णुवषट्कारो भूदभव्यभवत्प्रभु बुधकृद्बुधभृद्भावो भूदाल्मा भूदभावना। पूदाल्त्मा परमात्मा च मुक्तानां परमागदि अव्यया पुरुषा साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रताना पुरुषेश्वर नारसिंहवभुश्रीमान् केशव पुरुषोत्तमा सर्वशर्वशिवस्ताणुर्भूतादिर्निधिरव्यया संभवो भावनो भर्ता प्रभवा प्रभुरीश्वर स्वयंभुशम्भुरादित्य पुष्कराक्षो महास्वना अनादिनिधनो दाता विता दादादुरुत्तमा अप्रमेयो ऋषि केश पद्मनाभो अमरप्रभो विश्वकर्मा मनस्त्वष्टस्थविष्टस्तविरो ध्रुवा अग्राह्य श्वशदकृष्णो लोहिताक्षा प्रदर्दना प्रबुधा त्रिगुद्धामा पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठाश्रेष्ठप्रजापदि हिरण्यगर्भो भूगर्भो माधवो मधुसूतना ईशरो विक्रमी ध्वुन्नि मेताविक्रमक्रमा अनुत्तमो दुरादर्श कृतज्ञाकृतिरात्मवान् सुरेशा शरणं शर्मा विश्वरेदा प्रजा भव अह संवत्सरो व्याळ प्रत्ययः सर्वदर्शना अज सर्वेश्वरा सिद्धा सिद्धिसर्वाधिरच्युता वृषा आत्मा सर्वयोगविनिसृता वसुर्वसुमना सत्य समात्मा समिदः समा अमोकापुण्डरी काक्षो वृषकर्मा वृषाकृति रुद्रो बहुशिरा बभ्रोर्विश्ययो नेशुजेश्रवा अमरदाशाशदस्ताणोर्वरारोहो महातभाः सर्वगा सर्वविद्बानो विश्वक्सेनो जनार्दना वेदो वेदविदव्यङ्को वेताङ्गो वेदविद्कवि लोगाध्यक्षोऽसुराध्यक्षो धर्माध्यक्षकृदा कृदा चतुरात्मा चतुर्व्यूहा चतुर्द्रंष्टा चतुर्भुजा रामिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाधिजा अनगोविजयो जेदा विषयो निपुनर्वसु उपेन्द्रो वामनप्रांशूरमो गा शुचिरूर्जिता अदीन्द्रासङ्ग्रहा सर्गादृदात्मा वेद्यो वैद्य योगी वीराः माधवो महामायो महोत्साहो महाबला महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्विधि अनिर्देशोऽभुश्रीमानमेयात्मा महादिदृग्महेश्वासो महीभर्ता श्रीनिवासा सदां गदि अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पदी मरीजिर्दमनोऽहंसा सुवर्णो भुजगोत्तमा हिरण्यनाभसुधभा पद्मनाभप्रजापति अमृत्यु सर्वदृक्सिंहासन्ददा सन्धिमा स्थिरा अजो दुर्मस्ता विश्रुताल्मा सुरारिः गुरुर्गुरुदमो दा सत्यसत्यपराक्रमा निमिषो निमिष स्वग्री वाचस्पतिरुदारधि अग्रणी ग्रामिणि श्रीमान्यायानेदा समीरणा सहस्रमूर्धो विश्वाल्मा सहस्राशा सहस्रपाद आवर्तनो निवर्ताल् मा संवृदा सम्प्रमर्दना अहसंवर्त गोवहिनी सुप्रसादा प्रसन्नाल्मा विश्वदृग्विश्वविभु सत्कर्ता सकृदस्साधुर्जह्नुर्नारायणो नरा असंज्ञेयोऽप्रमेयाल्मा विशिष्टा शिष्टकृश्युजिः सिद्धार्थ सिद्धसङ्कल्पा सिद्धिदा सिद्धिसाधना वृषा हि वृषभो विष्णुर्वृषपर्वो वृषोदरा वर्धनो वर्धमानश्च विविक्ता श्रुधिसाकरा सुभुजो दुर्धरो वाल्मी महेन्द्रो वसुधो वसु नैघरूपो बृहद्रूवाशिविविष्टप्रकाशना ओजस्ते ज्योतिधर प्रकाशात्मा हृद्धस् स्पष्टाक्षरो मन्द्रश्चन्द्रां शूर्भास्करा अमृतां शूद्भवो भानो शशबिन्दुसुरेश्वर औषधं जगदस्सेधु सत्यधर्मपराक्रमा भूतभव्यभवन्नाद पवन पावनो नरा कामः कामगत्कान्दा काम कामप्रदप्रभो युगादिकृत्युगावर्तो निगमायो महाशना अदृश्यो व्यक्तरूपश्चा सहस्रजिदनन्दजिद् इष्टोऽविशिष्टशिष्टेष्टाशिखण्डीन हृषो वृषा क्रोधाः क्रोध कर्ता विश्वबाहुर्महेतरा अच्युदा प्रदिदा प्राणा प्राणदो वासवानुजा अभां निधिरधिष्ठा नामप्रमत्तप्रदिष्ठिदा स्कंद दुर्यो वरदो वायुवाहना वासुदेवो बृहद् आदिदेव पुरन्दरा अशोकस्तारणशूरा शौरीशूरजनेश्वर अनुकूलाशता वर्ता पल्मी पद्मनिवेक्षणा പത്മനാഭോരവീന്ദക്ഷാ പത്മഗർഭശരീരവൃദ് മഹർദ്ദിദ്ധോ വൃദ്ധാൽമാ മഹാക്ഷോ ഗരുജു ലോശര വോ ഭീമാ സമയജ്ഞോഹ വിർഹരി സർവക്ഷണലക്ഷണോ ലക്ഷ്മീവാൻ സമിതി ജയാ വിക്ഷരുോഹിതോ മാർഗോ ഹേ ദുർദാമോദര महीधरो महाभागो वेगवानमिदाशना उल्बवक्षोभणो देव श्रीगर्भपरमेश्वर करणं कारणं कर्ता विगर्ता गहनो गुहा व्यवसायो व्यवस्थाना संस्थानस्थानदोधृवा परर्दि परमस्पष्टा तुष्टापुष्टशुभेक्षणा रामो विरामो वी विरजो मार्गो नेयोनयोनय वीरशक्तिमतां श्रेष्ठा धर्मो धर्मविदुत्तमा वैगुण्डपुरुषप्राणा प्राणदप्रणवप्रद्युः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरदोक्ष च हृदु सुदर्शना काला परमेष्टि परिग्रहा उग्रसंवल्सरो दक्षो विश्रामो विश्वदक्षिणा विस्तारस्तावरस्ताणो प्रमाणं बीजमव्ययम् नर्तमहाकोशो महाभोगो महा महादना हनिविण्णस्तविष्टो बुर्धर्मयोपो महामगा नक्षत्रनेमी नक्षत्रे क्षमक्षामः समीहना यज्ञयज्यो महेज्यश्च कृतश्चत्रं शताङ्गधी सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवरदा सुमुगासूक्ष्मा सुघोषा सुगदा सुहृद् क्रोधो वीरबाहुर्वितारणा स्वाभना स्वशो व्यापिनैकात्मानैककर्मकृद् वल्सरो वल्सलो वल्सि रत्नगर्बोधनेश्वरा धर्मगृद् धर्मकृधर्मी सदक्षरमक्षरम् अविज्ञाता सहस्रां शोविता कृतलक्षणा गभस्तिनेमि सत्तस्था सिंहो बोधमहेश्वरा नादिदेवो महादेवो देवेशो देव उत्तरो गोपधिर्गुप्ता ज्ञानगम्यपुरातना शरीराभूदभृद्भोक्ता कपीन्द्रो भूरि दक्षिणा सोमभोमृतपोम पुरुजित्पुरुसत्तमा विनयोजयः सत्यसन्धो दाशार्हस्वात्ततां पदी जीवो विनीदः स्वाक्षी मुकुन्दोमिदविक्रमा अब्बो निधिर्नन्दात्मा महोदातिशयोऽन्ध अजोमहार्हस्वभावयोजितमित्रप्रमोदन आनन्दो नन्दनो नन्दा सत्यधर्मात्रिविक्रमा महर्षिकपिलाचार्य कृतज्ञो मेति निपदि त्रिपदादृदशाध्यक्षो महाशृङ्गो कृतान्धकृद् महावराह गोविन्द सुषेणःकनगाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरा वेदस्वाङ्गोजिदकृष्णो दृढस्सङ्कर्षणोच्युधा वरुणो वारुणो वृषा पुष्कराक्षो महामना भगवान् भगः आनन्दी वनमाली हलायुधा आदित्यो ज्योतिरादित्या सहिष्णुर्गतिसत्तमा सुधन्यागण्डपरशुधारुणो द्रविणप्रदा दिवस्पृक्सर्वदृग्व्यासामाजस्पतिरयोनिजा त्रिसामासामगः सामानिर्वाणं वेषजम्बिषग् संन्यासकृच्छमश्शान्तो निष्ठा शान्तिपरायणं शुपाङ्गा शान्तिदा सृष्टा कुमुदा कुवलेशया गोहिदौ गोपधिर्गोप्तां शभाष्वंशप्रिया अनिर्वर्तिनिवर्ताल् मासं क्षेप्ता श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमतां वरा श्रीदः श्रीशः श्रीनिवास श्रीनिधि श्रीविभावना श्रीधर श्रीधर श्रेया श्रीमां लोकत्रया स्वक्षा सङ्कषदानन्दो नन्दि ज्योतिर्गणेश्वर विजिदात्मा अविधेयात्मा सत्कीर्तिछिन्नसंशया उदीर्णा सर्वदक्षं शूरणीशश्चाशिधस्थिरा भूषयो भूषणो भूधिर्विशोकाशोकनाशना अर्च्युष्मान् अर्चितः कुम्भो विशुब्धात्मा विशोदन अनिरुदो

कालनेमिनिः वीरा शौरीशूरजनेश्वरा त्रिलोकात्मा त्रिलोकेशा केशवक्केशिहा हरि कामदेवा कामबाला कामी कामीकान्तकृदागमा अनिर्देशो बुरुविष्णुर्वीरोनं दोदनं जया ब्रह्मण्यो ब्रह्मगद्ब्रह्म ब्रह्मा ब्रह्मविवर्धना ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रिया महाक्रमो महाकर्मा महातेजा महोरगा महाक्रदुर्महा यज्वा महायज्ञो महा ವ ಪ್ರಿಯಸ್ತೋತ್ರಸ್ತರಣ್ಯ ಪುಣ್ಯಕೀರ್ತಿರಮಯ ಮನೋಜವೀರ್ಥಕರೋ ವಸುರೆತ ವಸುಪ್ರದ ವಸುಪ್ರದೋ ವಾಸು ದೇವೋ ವಸುರು ವಸುಮಾನ ಹವೀ ಸದ್ಗಧಿ ಸದ್ಗದೇ ಸತ್ತ ಸದ್ಭುಧಿ ಸತ್ಪರಾಯ ಶೂರಸೇನಾ ಯದೂಶ್ರೇಷ್ಠಾ ಸನ್ವಾ ಸುಮುನಾ ಬೂಧ ವಾಸೋ ಸರ್ವಾಸು ನಿಲಯೋ ನಲಾ ದರ್ಪ ದರ್ಪದೋ ದೃಪ್ತ दुर्दरोधापराजिता विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरौव्यक्ता शतमूर्तिशतानना एघोनैकसवा काकिं यत्तत्पदमनुत्तमं लोगबन्धुर्लोकनाथो माधवो भक्तवल्सला सुवर्णवर्णहे मा गोवराङ्गश्चन्दनां गदी वीरहाविषमशूनुगृता क्षीरजलश्चला अमानीमानदो मान्यो लोगस्वामी त्रिलोकदृक् सुमेधामेधजोदन्य सत्यमेधाधराधरा तेजो वृषो दिदिदरा सर्वश्चत्रपिदाम्बरा प्रग्रहो निग्रहो व्यग्रौ नैकशृङ्गो गदाग्रजा चतुर्मूर्तिचतुर्बाहो चतुर्व्यूहश्चतुर्गति चतुराल्त्मा चतुर्भावा समावर्तो अनिवृत्ताल्मा दुर्जयो दुरिदिक्रमा दुर्लभो దుర్గమో దుర్గా దురావాసో దురారి శుభాంగోలసారంగా సుదంధుస్తవర్ధన ఇన్ కర్మ మహాకర్మ కర్మ కృదాగమ

सहस्रार्ती निषूदना सहस्रार्थीसप्तजिह्वासप्तैदा सप्तवाहना अमूर्तिरणगोचिन्त्यो भयकृद्भयनाशना अणुर्भिहकशस्थूलो गुणबन् निर्गुणो महान् अदृधा सुदृद स्वास्या प्राग्वंशो वंशवर्धना भारकदि योगी योगीश सर्वकामदा आश्रमश्रवणक्षामा सुपर्णो वायुवाहना धनुर्धरो धनुर्वेदो दण्डो दमहितातमा अपराजि सर्वसहो नियन्दा नियमोयमा स्वात्वान् स्वात्तिगसत्य सत्यधर्मपरायण अभिप्राया प्रियार्होर्हा प्रे प्रेतिवर्धन विहाय सगदि ज्योति सूर्यजि हृद विभु रिविर्विरोचन सूर्या सविता रविलोचन अनन्दो हृदबुद्भोक्तो सुखतो नैगजोऽग्रज हनिर्विण्णः सदा महर्षि लोगाधिष्ठानमल्बुद सनात् सनातनतमा कपिला कबिरव्यया सुस्ति दा सुस्तिगृस्वस्ति सुस्तिभुक् सुस्ति, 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 सुस्ति दक्षिणा कुण्डरी अरौ द्रौकुण्डरीचक्री विक्रम्युर्जीदशासना शब्दादिगः शब्दसहा शिशिरश्रवरीकरा अक्रूरा पेशलो दक्षो दक्षिणक्षमिणां वरा विद्यत्तमोविदभयः पुण्यश्रवणकीर्तना उत्तारणो दुष्कृदेहा वीरहा वीरहारक्षणः सन्तो जीवनपर्यवस्थिता अनन्दरूपो नन्द श्रीजितमण्णुर्भयामहा चतुरश्रोगभीराल्त्मा विदिशव्याधिशोदिषा अनादिभूर्भुवो लक्ष्मीसुवीरो ഗദ ജനനോ ജന ഭീമോ ഭീമ പരാ ആധാര നിലയോ ദാദ പുഷ്പസ പ്രജാഗര ഊദഗ സത്പാദാജാര പ്രാണദ പ്രണവപ്പണ പ്രമാണം പ്രാണനിലയാണ പ്രാണജീവന ദ വിദേ കാൽമജന്മ സവിത പ്രപിതാമഹ यज्ञो यज्ञपतिर्यज्वा यत्य यज्ञाङ्गो यज्ञवाहना यज्ञप्रयज्ञकृ यज्ञि यज्ञबुक् यज्ञसाधना यज्ञान्तकृयज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैकाना सामगायना देवगीनन्दना सृष्टा च पापनाशना नन्दकी चक्रे शार्गदन्यगतादरा रतङ्गपाणिरक्ष्वभ्यः सर्वप्रहरणायुत श्री सर्वप्रहरणायुध ॐ नम इति वनमालीगदी शाङ्गी शङ्गी चक्रीचनं दगी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु